अथ ऋग्वेदे द्वितीयाष्टके द्वितीये मण्डले सप्तमोऽध्यायः चतुर्विंशं सूक्तम् षोडशर्चस्यास्य सूक्तस्य शौनको गृत्समदर्षिः प्रथमर्चो दशम्याश्च बृहस्पतिः द्वितीयाद्यष्टानामेकादश्यास्त्रयोदश्यादि चतश्रीणाञ्च ब्रह्मणस्पतिः द्वादश्याश्चेन्द्रा ब्रह्मणस्पति देवताः प्रथमाद्येकादशर्चं त्रयोदश्यादित्रिजस्य च जगति द्वादशी षोडश्योश्च त्रिष्टुप् छन्दसि हरिः ॐ सेमामभिड्ढि प्रवृतिं य ईशिषेया विधेम नवया महागिरा यथा नो मीढ्वांस्तव ते सखा तव बृहस्पते श्रीसधः सोतनो मतिम् यो नन्त्वान्यन मन्योजसोतादर्धर्मन्युना शम्बराणि वि प्राच्यावयदच्युता ब्रह्मणस्पतिरा चाभिषद्वसुमन्तं विपर्वतम् तद्देवानां देवतमाय कर्त्वमशरथ्नं दृढः ब्रदन्तवीळिता उद्गा आजदभिनद्ब्रह्मणा बलमगूहत्तमो व्यचक्षयत्स्वः अश्मास्यमवतं ब्रह्मणस्पतिर्मधुधारमभि यमोजसा तृणत् तमेव विश्वे पपिरे स्वर्दृशो बहुसाकं शिशिचुरुत्समुद्रिणम् स नाता काचिद्भुवना भवित्वा माद्भिः शरद्भिर्दुरोवरन्तवः अयतन्ताचरन्तोऽन्यदन्यदिद्या चकारवयुना ब्रह्मणस्पतिः अभिनक्षन्तोऽभियेतमानशुर्निधिं पणीनाम् परमं गुहाहितम् ते विद्वांसः प्रतिचक्ष्यानृता पुनर्यत ऊआयन्तदुदीयुराविषम् ऋतावानः प्रतिचक्ष्यानृता पुनरात आतस्थुः कवयो महस्पथः ते बाहुभ्यां धमितमग्निमश्मनि नकिः शो अस्त्यरणो जहुर्हितम् ऋतज्येन क्षिप्रेण ब्रह्मणस्पतिर्यत्र वष्टिप्र तदश्नोति धन्वना तस्य साध्वीरिषवो याभिरस्यति नृचक्षसो दृशये कर्णयो नयः स संनयः स विनयः पुरोहितः स सुष्टुतः स युधि ब्रह्मणस्पतिः चाक्ष्मो यद्वाजं भरते मति धनादित्सूर्यस्तपति तप्यतुर्वृथा बिभु प्रभु प्रथमं मेहनावतो बृहस्पतेः सुविदत्राणि राध्या इमा सातानि वेण्यस्य वाजिनो येन जना उभये भुञ्जते विषः यो वरे वृजने विश्वथा बिभुर्महामुरण्वः शवसावक्षित स देवो देवान् प्रति पप्रथे पृथु विश्वेदु ता परिभूर्ब्रह्मणस्पतिः विश्वं सत्यं मघवानायुवोरिदापश्चन
प्रोमिनन्ति व्रतं वाम् अच्छेन्द्रा ब्रह्मणस्पति हविर्नोन्नं युजेव वाजिना जिगातम् उताशिष्ठा अनुशृण्वन्ति वह्नयः सभेयो विप्रो भरते मतीधना बीळुद्वेषा अनुवशारिणमाददिः सह बाजी समिथे ब्रह्मणस्पतिः ब्रह्मणस्पतेरभवद्यथावशम् सत्यो मन्युर्महि कर्मा करिष्यतः योगा उदाजत्स दिवेवि चाभजन्महीव रीतिः शवसा सरत्पृथक् ब्रह्मणस्पते सुयमस्य विश्वः रायः श्यामरथ्यो वयस्वतः वीरेषु वीराँ उपपृङ्धिनस्त्वं यदीशानो ब्रह्मणा वेषि मे हवम् ब्रह्मणस्पते त्वमस्य यन्ता सूक्तस्य बोधितनयं च जिन्वा विश्वं तद्भद्रं यदवन्ति देवा बृहद्वदेमविदधे सुवीराः पञ्चविंशं सूक्तम् पञ्चदशर्चस्यास्य सूक्तस्य शौनको गृत्समदर्षिः ब्रह्मणस्पतिर्देवता जगती छन्दः ॐ इन्धानो अग्निं बनवद्बनुष्यतः कृतब्रह्मा शूशुवद्रातहव्य इत् जातेन जातमति स प्रसर्सृते यम्यं युजं कृणुते ब्रह्मणस्पतिः वीरेभिर्वीरान्वनवद्वनुष्यतो गोभीरयिं पप्रथद्बोधति त्मना तोकं च तस्य तनयं च वर्धते यम्यं युजं कृणुते ब्रह्मणस्पतिः सिन्धुर्नक्षोदः शिमीवाङ्घ्रिघायतो वृषेवभद्रीङ्रभि वष्टयोजसा अग्नेरिव प्रसितिर्नाः वर्तवे यम्यं युजं कृणुते ब्रह्मणस्पतिः तस्मा अर्षन्ति दिव्या असश्चतः सा सत्त्वभिः प्रथमो गोषु गच्छति अनिभृष्टतविशिर्हन्त्योजसा यम्यं युजं कृणुते ब्रह्मणस्पतिः तस्मा इद्विश्वे धुनयन्त सिन्धवोच्छिद्रा शर्मदधिरे पुरूणि देवानां सुम्ने सुभगः स एधते यम्यं युजं कृणुते ब्रह्मणस्पतिः षड्विंशं सूक्तम् चतुर्ऋचस्यास्य सूक्तस्य शौनको गृत्समदर्षिः ब्रह्मणस्पतिर्देवता जगती छन्दः ॐ ऋजुरिच्छंसो भनवद्भनुष्यतो देवयन्निददेवयन्तमभ्यसत् सुप्रावीरिभनवत्पृत्सु दुष्टरम् यज्वेदयज्ञोर्भि भजाति भोजनम् यजस्ववीरप्रभिः मनायतो भद्रं मनः कृणुष्व वृत्रतूर्ये हविष्कृणुष्व सुभगो यथा ससि ब्रह्मणस्पतेरव आवृणीमहे स इञ्जनेन स विषा स जन्मना सपुत्रैर्वाजं भरते धना नृभिः देवानां यः पितरमाविवासदि
श्रद्धामना हविषा ब्रह्मणस्पतिम् यो अस्मै हव्यैर्घृतवद्भिरविधत्प्र तं प्राचानयति ब्रह्मणस्पतिः उरुष्यति मम हसो रक्षति ऋषोऽङ्गोश्चिदस्म उरुचक्रिरद्भुतः सप्तविंशं सूक्तम् सप्तदसर्चस्यास्य सूक्तस्य गृत्समदो गार्त्समदः कूर्मो वारिषिः आदित्या देवताः त्रिष्टुप्छन्दः ॐ इमा गिर आदित्येभ्यो घृतश्नुः सनादराजभ्यो जुह्वा जुहोमि शृणोतु मित्रो अर्यमा भगो नस्तु विजातो वरुणो दक्षो अंशः इमं स्तोमं सक्रतवो मे अद्य मित्रो अर्यमा वरुणो जुषन्त आदित्या सह शुचयो धारपूता अब्रिजिना अनवद्या अरिष्टाः त आदित्या स उरवो गभीरा अदब्धासो दिप्सन्तो भूरियक्षाः अन्तः पश्यन्ति वृजिनोत साधु सर्वं राजभ्यः परमाचिदन्ति धारयन्त आदित्यासो जगत्स्था देवा विश्वस्य भुवनस्य गोपाः दीर्घाधियो रक्षमाणा असुर्यमृता वानश्च यमाना ऋणानि विद्यामादित्या अवसो वो अस्य यदर्यमन्वय आचिन्मयो भु युष्माकं मित्रा वरुणा प्रणीतौ परिष्वभ्रे वधुरितानि बृज्याम् सुगो हि वो अर्यमन्मित्रपन्था अनृक्षरो वरुण साधुरस्ति तेनादित्या अधिवोचतानो यच्छतानो दुष्परिहन्तु शर्म पिपर्तु नो अदिति राजपुत्रादि द्वेषांस्यर्यमा सुगेभिः बृहन्मित्रस्य वरुणस्य शर्मोप श्यामपुरुवीरा अरिष्टाः तिश्रो भूमिर्धारयन्द्रीङ्मृत द्यून्त्रीणि व्रता विदथे अन्तरेषाम् ऋतेनादित्या महिवो महित्वम् तदर्यमन्वरुणमित्रचारु त्रीरोचना दिव्या धारयन्त हिरण्ययाः शुचयो धारपूताः अस्वप्नजो अनिमिषा अदब्धा उरुशंसारिजवे मर्त्याय त्वं विश्वेशं वरुणासि राजा ये च देवा असुर ये च मर्ताः शतं नोराश्वशरदो विचक्षे श्यामायूंषि सुधितानि पूर्वा न दक्षिणाभिचिकिते न सव्या न प्राचीनमादित्या नो तपश्चा पाक्या चिद्वसवो धीर्या चिद्युष्मानीतो अभयं ज्योतिरस्याम् यो राजभ्यरितनिभ्यो ददाश यं वर्धयन्ति पुष्टयश्च नित्याः स रेवान्याति प्रथमो रथेन वसुधावा विदथेषु प्रशस्तः शुचिरपः सूयवसा अदब्ध उपक्षेति वृद्धभयाः सुवीरः न किष्टं घ्नन्त्यन्तितो न दूराद्य
आदित्यानां भवति प्रणीतौ अदिते मित्र वरुणो तमृळयद्भो वयं चक्रिमा कच्चिदागः उर्वश्यामभयं ज्योतिरिन्द्र मानो दीर्घा अभिनशन्तमिश्राः उभे अस्मै पीपयतः समीची दिवो वृष्टिं सुभगो नाम पुष्यन् उभाक्षया बाजयन्याति पृत्सुभावर्धौ भवतः साधु अस्मै यावो माया अभिद्रुहे यजत्राः पाशा आदित्या रिपवे विचृत्ताः अश्वेवतां अतियेषं रथेनारिष्टा उरावा शर्मन्स्याम माहं मघो नो वरुणप्रियस्य भूरिदाब्न आबिदं शूनमापेः मारायो राजन् सुयमादवस्थाम् बृहद्वदेम विदथे सुवीराः अष्टाविंशं सूक्तम् एकादशर्चस्यास्य सूक्तस्य गृत्समदो गार्त्समदः कूर्मो वारिषिः वरुणो देवता त्रिष्टुप्छन्दः ॐ इदं कवेरादित्यस्य स्वराजो विश्वानि शान्त्यभ्यस्तु मन्ना अतियो मन्द्रो यजथाय देवः सुकीर्तिं भिक्षे वरुणस्य भूरेः तव व्रते सुभगासः श्यामस्वाध्यो वरुणतुष्टुपांसः उपायन उषसां गोमतीनामग्नयो न जरमाणा अनुद्योन् तव श्यामपुरुवीरस्य शर्मन्नुरुशंसस्य वरुणप्रणेतः यूयं नः पुत्रा अदितेरदब्धा अभिक्षमध्वं युज्याय देवाः प्रसीमादित्यो असृजद्विधर्तां ऋतं सिन्धवो वरुणस्य यन्ति न श्राम्यन्ति न विमुचन्त्येते वयो न पप्तु रघुया परिज्मन् विमच्छ्रथाय रसनामिवाग रिध्यामते वरुणखामृतस्य मातन्तुश्छेदि वयतो धियं मे मा मात्रा शार्यपसः पुरऋतोः अपो सुम्यक्षवरुणभियसं मत्सम्राल्रितावो नु मा गृभाय दामेव वत्साद्वि मुमुग्ध्यंहो नहि त्वदारे निमिषश्चनेशे मानो बधैर्वरुणयेत इष्टावेनः कृण्वन्तमसुरभ्रीणन्ति मा ज्योतिषः प्रवसथा निगन्मविषु मृधा शिश्रथो जीवसे नः नमः पुराते वरुणोत नूनमुता परं तु विजात ब्रवाम त्वेहिकं पर्वते न श्रुतान्यप्रच्युतानि दूर्लभव्रतानि परिणासावीरधमत्कृतानि माहं राजन्नन्यकृतेन भोजम् अव्युष्टा इन्नु भूयसीरुषास आनो जीवान्वरुणतासुषाधि यो मे राजन्युज्यो वा सखा वा स्वप्ने भयं भीरवे मह्यमाः
ते नो वायो दिप्सति नो वृको वा त्वं तस्माद् वरुण पाह्यस्मान् माहं मघोनो वरुण प्रियस्य भूरिदाब्न आविदं शूनमापेः मा रायो राजन् सुयमादव स्थाम् बृहद्वदेम विदथे सुवीराः एकोनत्रिंशं सूक्तम् सप्तर्चस्यास्य सूक्तस्य गृत्समदो गार्त्समदः कूर्मो वा ऋषिः विश्वे देवा देवताः त्रिष्टुप्छन्दः ॐ धृतभ्रद आदित्या इषिरा आरे मत्कर्त रहसूरिवागः शृण्वतो वो वरुणमित्रदेवा भद्रस्य विद्वाँ अवसेहुवेवः यूयं देवाः प्रमतिर्यूयमोजो यूयं द्वेषांसि सनुतुर्युयोत अभिक्षत्तारो अभिचक्षमध्वमद्याचनो मृळयता परं च किमु नु वः तृणवामा परेण किं सनेन बसव आप्येन यूयं नो मित्रा वरुणादिते च स्वस्तिमिन्द्रामरुतो दधात हये देवायूयमिदापयः स्थोते मृळत नाधमानाय मह्यम् मा वो रथो मध्यमवाल्रिते भून्मा युष्मा वत्स्वापिषु श्रमिष्मा प्रव एको मिमय भूर्यागो यन्मा पितेव कितवं शशास आरे पाशा आरे अघानि देवा मामाधि पुत्रे विमिब ग्रभीष्ट अर्बाञ्चो अद्या भवता यजत्रा आवोहार्दि भयमानो व्ययेयम् त्राध्वं नो देवा निजुरो वृकस्य त्राध्वं कर्ता दवपदो यजत्राः माहं मघोनो वरुणप्रियस्य भूरिदाब्न आविदं शूनमापेः मा रायो राजन् सुयमादवस्थाम् बृहद्वदेम विदथे सुवीराः त्रिंशं सूक्तम् एकादशर्जस्यास्य सूक्तस्य शौनको गृत्समदर्शिः प्रथमादिपञ्चर्चां सप्तम्या अष्टम्या उत्तरार्धर्चस्य दशम्याश्चेन्द्रः षष्ठ्या इन्द्रा सोमौ अष्टम्या पूर्वार्धर्चस्य सरस्वती नवम्या बृहस्पतिः एकादश्याश्च मरुतो देवताः प्रथमादिदशर्चां त्रिष्टुप् एकादश्याश्च जगति छन्दसि ॐ ऋतं देवाय कृण्वते सवित्र इन्द्रायाहिघ्ने नारमन्त आपः अहरहर्यात्यक्तुरपां कियात्या प्रथमः सर्ग आसाम् यो वृत्राय सिनमत्रा भरिष्यत्प्र तं जनित्री विदुष उवाच पथोरदन्तीरनुजोषमस्मै दिवे दिवे धुनयो यन्त्यर्थम् ऊर्ध्वो ह्यस्थादध्यन्तरिक्षेधा वृत्राय प्रबधं जभार मिहम्बसान उपहीम दुद्रोत्तिग्मायुधो अजयच्छत्रुमिन्द्रः बृहस्पते तपुषाश्नेव विद्य
बृहद्वरसो असुरस्य वीरान् यथा जगन्ध धृषता पुरा चिदेव जहि शत्रुमस्माकमिन्द्र अवक्षिप दिवो अश्मानमुच्चायेन शत्रुं मन्दसानो निजूर्वाः तोकस्य सातौ तनयस्य भूरेरस्मान् अर्धं कृणुतादिन्द्रगोनाम् प्रहि क्रतुं बृहथोऽयं वनुथो रध्रस्यास्थो यजमानस्य चोदौ इन्द्रा सोमायुवमस्मान् अविष्टमस्मिन् भयस्थे कृणु तमुलोकम् न मातमन्न श्रमन्नोत तन्द्रन्न वोचाम मा सुनोतेति सोमम् यो मे पृणाद्यो ददद्यो निबोधाद्यो मा सुन्वन्तमुपगोभिरायत् सरस्वति त्वमस्मान् अविड्ढि मरुत्वती धृषति जेषि शत्रून् त्यं चिच्छर्धन्तं तविषीयमाणमिन्द्रो हन्ति वृषभं षण्डिकानाम् यो नः सनुत्य उतवा जिघत्नु रभिख्याय तं तिगितेन विद्या बृहस्पत आयुधैर्जेषि शत्रून् द्रुहेरीषन्दं परिधेहि राजन् अस्माकेभिः सत्त्वभिः शूरशूरैर्वीर्या कृधियानि ते कर्त्वानि ज्योगभूवन्ननु धूपितासो हत्वी तेषाम भरानो वसूनि तं वः शर्धं मारुतं सुम्नयुर्गिरोप ब्रुवे नमसा दैव्यं जनम् यथारयिं सर्ववीरं नशामः अपत्यसाचं श्रुत्यं दिवे दिवे एकत्रिंशं सूक्तं सप्तर्चस्यास्य सूक्तस्य शौनको गृत्समदर्शिः विश्वे देवा देवताः प्रथमादिषडर्चां जगति सप्तम्याश्च त्रिष्टुप् छन्दसि ॐ अस्माकं मित्रावरुणावतं रथमादित्यै रुद्रैर्वसुभिः स चाभुवा प्रयद्वयो न पप्तन्वस्मनस्वरि श्रवस्य वो हृषीवन्तो वनर्षदः अधस्मान उदवता सजोषसो रथं देवासो अभिविक्षुवाजयुं यदा शवः पद्याभिस्तित्रतो रजः पृथिव्याः सानौ जङ्घनन्त पाणिभिः उतस्य न इन्द्रो विश्वचर्षणिर्दिवः शर्धेन मारुतेन सुक्रतुः अनुनुस्थात्यवृकाभिरूतिभि रथं महेशनये भाजसातये उतस्य देवो भुवनस्य सक्षणिस्त्वष्टा घ्नाभिः सजोषा जूजुवद्रथम् इळाभगो बृहद्दिवोतरोदसी पूषा पुरं धिरश्विनावधापति उतत्ये देवी सुभगे मिथुदृशोषा सानक्ता जगतामपि जुवा स्तुषे यद्वां पृथिविनव्यसा वचः स्थातुश्च वयस्त्रिभया उपस्थिरे उतवः शंशु शिजामिव स्मस्य हिर्बुध्न्योज एकपादुत
त्रितरिभुक्षाः सविता च नो दधेपाम् न पादाशुहेमा धियाशमि एतावो भस्म्युद्यता यजत्रा अतक्षन्नायवो नव्यसेसम् श्रवस्यवो भाजं चकानाः सप्तिर्नरथ्यो अहाधीतिमश्याः द्वात्रिंशं सूक्तम् अष्टर्चस्यास्य सूक्तस्य शौनको गृत्समदर्षिः प्रथमर्चो द्यावा पृथिव्यौ द्वितीया तृतीययोरिन्द्रस्त्वष्टावा चतुर्थी पञ्चम्यो राका षष्ठी सप्तम्योः सिनीवाली अष्टम्याश्च लिङ्गोक्ता देवताः प्रथमादिपञ्चर्चां जगति षष्ठ्यादित्रिचस्य चानुष्टुप् छन्दसि ॐ अस्य मे द्यावा पृथिवीरितायतो भूतमवित्रीवचसः शिशासतः ययोरायुः प्रतरं ते इदं पुरा उपस्तुते वसूयुर्वाम् महो दधे मानो गुह्यारिप आयोरहन्दभन्मा न आभ्योरीरधो दुच्छुनाभ्यः मानो वियौः सख्या विद्धितस्य नः सुम्नायता मनसा तत्त्वे महे अहेळता मनसा सृष्टिमा बहदुहानां धेनुं पिप्युषीमसश्चतम् पद्याभिराशुं वचसा च वाजिनं त्वां हिनोमि पुरुहूत विश्वः राकामहं सुहवां सुष्टुते हुवे शृणोतु नः सुभगा बोधतुत्मना सीव्यत्वपः सूच्याच्छिद्यमानया ददातु वीरं शतदाय मुख्यम् यास्ते राके सुमतयः सुपेशशो याभिर्ददासि दाशुषे बसूनि ताभिर्नो अद्य सुमना उपागहि सहस्रपोषं सुभगेरराणा सिनीबालिप्रथुष्टुके या देवानामसिस्वसा जुषस्वाहव्यमाहुतं प्रजां देवि दिदिड्ढिनः या सुबाहुः स्वङ्गुरिः शुषुमा बहुसूवरी तस्यै विष्पत्न्यै हविः सिनीबाल्यै जुहोतना या गुङ्गूर्या सिनीबाली या राका या सरस्वती इन्द्राणी मौह ऊतये वरुणानीं स्वस्तये अथ चतुर्थोऽनुवाकः त्रयस्त्रिंशं सूक्तम् पञ्चदशर्चस्यास्य सूक्तस्य शौनको गृत्समदर्षिः रुद्रो देवता त्रिष्टुप्छन्दः ॐ आते पितर्मरुतां सुम्नमेतु मानः सूर्यस्य सन्दृशो युयोथाः अभिनो वीरो अर्वति क्षमेत प्रजाये महि रुद्रप्रजाभिः त्वादत्तेभिरुद्रशन्तमेभिः शतं हिमा अशीयभेषजेभिः व्यस्मद्वेषो वितरं व्यंहो व्यमीवाश्चातयस्वाभिशुचिः श्रेष्ठो जातस्य रुद्रश्रियासि
तवस्तमस्तवसां वज्रबाहो शर्षिणः पारमंहसः स्वस्ति विश्वा अभीतिरपसो युयोधि मात्वा रुद्रचुक्रुधामा नमोभिर्मा दुष्टुते वृषभमासहूति उन्नो वीरां अर्पय भेषजेभिर्भिषक्तमं त्वा भिषजां शृणोमि हवीमभिर्हवते यो हविर्भिरवस्तोमेभिरुद्रं दिशीय ऋदूदरः सुहवो मानो अस्यै बभ्रुः सुशिप्रो रीरधन्मनायै उन्माममन्दवृषभो मरुत्वान् त्वक्षीयसा वयसा नाधमानम् घृणीवच्छायामरपा अशीया विवासेयं रुद्रस्यासुम्नम् क्वस्याते रुद्रमृळया कुरहस्तो यो अस्ति भेषजो जलाशः अपभर्तारपसो दैव्यस्याभिनुमा वृषभचक्षमीथाः प्रबभ्रवे वृषभायश्विति च महो महीं सुष्टुतिमीरयामि नमस्या कल्मलीकिनं नमोभिर्गृणीमसि त्वेषं रुद्रस्य नाम स्थिरेभिरङ्गैः पुरुरूप उग्रो बभ्रुः शुक्रेभिः पिपिशे हिरण्यैः ईशानादस्य भुवनस्य भूरेर्नाबाहु योषद्रुद्रादसुर्यम् अर्हन् विभर्षि सायकानि धन्वार्हन्निष्कम् यजतम् विश्वरूपम् अर्हन्निदम् दयसे विश्वमभ्वम् न वा ओजीयो रुद्र त्वदस्ति स्तुहि श्रुतम् गर्तसदम् युवानम् मृगम् न भीम मुपहत्नुमुग्रम् मृळाजरित्रे रुद्रस्तवानोऽन्यन्ते अस्मन्निवपन्तु सेनाः कुमारश्चित्पितरं वन्दमानं प्रतिनानाम रुद्रोपयन्तम् भूरेर्दातारं सत्पतिं गृणीषे स्तुतस्त्वं भेषजारास्यस्मे यावो भेषजा मरुतः शुचीनि याशं तमावृषणो यामयोभु यानि मनुरवृणीता पिता नस्ता शंचयोश्च रुद्रस्य वश्मि परिणो हेति रुद्रस्य वृज्याः परित्वेषस्य दुर्मतिर्महीगात् अवस्थिरा मगभद्भ्यस्तनुष्व मेढुस्तोकाय तनयाय मृळा एवा बभ्रो वृषभचेकितान् यथा देव न हृणीषे न हंसि हवनश्नुन्नो रुद्रेह बोधि बृहद्वदेम विदधे सुवीराः चतुस्त्रिंशं सूक्तम् पञ्चदशर्चस्यास्य सूक्तस्य शौनको गृत्समदर्शिः मरुतो देवता प्रथमादिचतुर्दशर्चां जगति पञ्चदश्याश्च त्रिष्टुप्छन्दसि ॐ धारावरा मरुतो धृष्णोजसो मृगा न भीमास्तविषीभिरर्चिनः अग्नयो न शुशुचा नारिजीषिणो भ्रिमिं धमन्तो अपगा अवृण्वत
द्यावो नस्त्रिभिश्चितयन्तखादिनो व्याभ्रियानाद्युतयन्तवृष्टयः रुद्रो यद्वो मरुतो रुक्मवक्षसो वृषादनि पृष्ण्याः शुक्र ऊधनि उक्षन्ते अश्वाङ् अत्याङ् इवाजिषु नदस्य कर्णैस्तुरयन्त आशुभिः हिरण्यशिप्रा मरुतोदविध्वतः प्रिक्षम्याथ पृषतीभिः समन्यवः पृक्षेता विश्वा भुवना बवक्षिरे मित्राय वा सदमाजीरदानवः पृषदस्वासो अनबभ्रराधस ऋजिप्यासो न भयुनेषु धूर्षदः इन्धन्वभिर्धेनुभिरप्सदूदभिरध्वस्मभिः पतिभिर्भ्राजदृष्टयः आहंसासो नः स्वसराणि गन्तन मदोर्मदाय मरुतः समन्यवः आनो ब्रह्माणि मरुतः समन्यवो नराम् न शंसः सवनानि गन्तन अश्वामिव पिप्यत धेनुमूधनि कर्ता धियं जरित्रे बाजपेशसम् तं नोदातमरुतो भाजिनं रथ आपानं ब्रह्मचितयद्दिवे दिवे इषं स्तोत्रिभ्यो वृजनेषु कारवे सनिं मेधामरिष्टं दुष्टरं सहः यद्युञ्जते मरुतो रुक्मवक्षसोऽश्वान्रथेषु भग आसुदानवः धेनुर्न शिश्वे स्वरसेषु पिन्वते जनाय रातहविषे महीमिषम् यो नो मरुतो वृकतातिमर्त्यो रिपुर्दधे बसवो रक्षतारिषः वर्तयत तपुषा चक्रियाभि तमवरुद्रा अशसो हन्तनावधः चित्रं तद्वो मरुतो यामचेकिते पृष्ण्या यदूधरप्यापयो दुहुः यद्वा निदे नवमानस्य रुद्रियास्त्रितं जराय जुरुता मदाभ्याः तान्वो महो मरुत एव याब्नो विष्णोरेषस्य प्रभृथे हवामहे हिरण्यवर्णान् ककुहान्यतश्रुचो ब्रह्मण्यन्तः शंस्यं राधईमहे ते दशग्वाः प्रथमा यज्ञमूहिरे तेनो हिन्वन्तु शशो व्युष्टिषु उषानरामीररुणैरपोर्णुते महो ज्योतिषा शुचता गो अर्णसा ते क्षोणीभिररुणेभिर्नाञ्जिभिः रुद्रारितस्य सदनेषु वावृधुः निमेघमाना अत्येन पाजसा सुश्चन्द्रं वर्णं दधिरेषु पेशसम् ताँ इयानो महिबरूथमूदय उपघेदेना नमसा गृणीमसि त्रितो नायान् पञ्चहोत्रीनभिष्टय आववर्तदवराञ्चक्रियावसे ययारध्रं पारयथात्यं हो ययानिदो मुञ्चथा वन्दितारम्
अर्वाचि सामरुतो याव उतिरो शुवाश्रेव सुमतिर्जिगातु पञ्चत्रिंशं सूक्तं पञ्चदशर्चस्यास्य सूक्तस्य शौनको गृत्समदर्शिः अपां नपाद् देवता त्रिष्टुक्षन्दः ॐ उपेम श्रिक्षिवाजयुर्वचस्यां च नो दधीतनाद्यो गिरो मे अपां नपादाशु हेमा कुवित्स शुपेशसस्करति जोषिषद्धि इमं स्वस्मै हृद आसुतष्टं मन्त्रं वोचेम कुविदस्य वेदत् अपां नपादसूर्यस्य मह्ना विश्वान्यर्यो भुवना जजान समन्यायन्त्युपयन्त्यन्याः समानमूर्भं नद्यः पृणन्ति तमु शुचिं शुचयो दीदिवां समपां नपातं परितस्थुरापः तमस्मेरायुवतयो युवानं मर्मृज्यमानाः पर्यन्त्यापः स शुक्रेभिः शिक्वभिरेव दस्मे दीदाया निध्मो घृतनिर्णिगप्सु अस्मै तिश्रो अभ्यथ्याय नारीर्देवाय देवीर्दिदिशन्त्यन्नम् कृता इवोपहि प्रसर्से अप्सु स पीयूषं धयति पूर्वसूनाम् अश्वस्यात्र जनिमास्य च स्वर्द्रुहो ऋषः सम्प्रितः पाहि सूरीन् आमासु पूर्षु परो अप्रमृश्यं नारदयोऽपि न शन्नानृतानि स्व आदमे सुदुघायस्य धेनुः स्वधां पीपाय सुभ्वन्नमत्ति सो अपां नपादूर्जयन्नप्स्वन्तर्भसुदेवाय विधते बिभाति यो अप्स्वा शुचिना दैव्येन रिता वाजस्र उर्बिया बिभाति वया इदन्या भुवनान्यस्य प्रजायन्ते विरुधश्च प्रजाभिः अपां नपादाह्यस्थादुपस्थं जिह्मानामूर्ध्वो विद्युतं वसानः तस्य ज्येष्ठं महिमानं वहन्तीर्हिरण्यवर्णाः परियन्ति यौहीः हिरण्यरूपः स हिरण्यसन्द्रिगपाम् नपात्सेदु हिरण्यवर्णः हिरण्ययात्परियोनेर्निषद्या हिरण्यदादत्यन्नमस्मै तदस्यानीकमुतचारुनामापीच्यं वर्धते नप्तुरपाम् यमिन्धते युवतयः समित्था हिरण्यवर्णं घृतमन्नमस्य अस्मै बहूनामवमाय सख्ये यज्ञैर्विधेम नमसा हविर्भिः संसानुमार्ज्मि दिधिषामि बिल्मैर्दधाम्यन्नैः परिवन्दरिग्भिः स ईं वृषा जनयत्तासु गर्भम् स ईं शिशुर्धयति तं रिहन्ति सो अपां नपादन बिम्लातवर्णोऽन्यस्येवेह तन्वा विवेश अस्मिन् पदे परमेतस्थिवां समध्वस्मभिर्विश्वः दीदिवांसम्
आपो नप्त्रे घृतमन्नं वहन्ति स्वयमत्कैः परिदीयन्ति यौहीः अयां समग्ने सुक्षितिं जनायायां समु मघवद्भ्यः सुवृक्तिं विश्वं तद्भद्रं यदवन्ति देवा बृहद्वदेम विदथे सुवीराः षट्त्रिंशं सूक्तम् षड्रिचस्यास्य सूक्तस्य शौनको गृत्समदर्षिः प्रथमर्च इन्द्रो मधुश्च द्वितीयाया मरुतो माधवश्च तृतीयायास्त्वष्टा शुक्रश्च चतुर्थ्या अग्निः शुचिश्च पञ्चम्या इन्द्रो नभश्च षष्ठ्याश्च मित्रा वरुणौ नभस्यश्च देवताः जगती छन्दः ॐ तुभ्यं हिन्वानो वसिष्ठ गा अपो दुःक्षंसीमविभिरद्रिभिर्नरः पिबेन्द्र स्वाहा प्रभुतं वषट्कृतं होत्रादा सोमं प्रथमो य ईशिषे यज्ञैः सम्मिश्लाः पृषतीभिर्ष्टिभिर्या मच्छुभ्रासो अञ्जिषु प्रिया उत आसद्या बर्हिर्भरतस्य सूनवः पोत्रादा सोमं पिबता दिवो नरः अमेव नः सुहवा आहि गन्दन निबर्हिषि सदतनारणिष्टन अथ मन्दस्वजुजुषाणो अन्धसस्त्वष्टर्देवेभिर्जनिभिः सुमद्गणः आवक्षि देवाङ्गिह विप्रयक्षि चोषन्होतर्निषदायोनिषुत्रिषु प्रतिभिः प्रस्थितं सौम्यं मधुपिवाग्निध्रात्तव भागस्य तृप्णुहि एष स्यते तन्वो नृम्णवर्धनः सह ओजः प्रदिवि बाह्योर्हितः तुभ्यं सुतो मघवन् तुभ्यमाभृतस्त्वमस्य ब्राह्मणादा त्रिपत्पिब जुषेधां यज्ञं बोधतं हवस्य मे सत्तो होता निविदः पूर्व्या अनु अक्षाराधाना नम एत्यावृतं प्रशास्त्रादा पिबतं सौम्यं मधु ॐ इति द्वितीयाष्टके सप्तमोऽध्यायः।